श्रीगणेशाय नमः। अथ श्रीगङ्गा स्तोत्रम्। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार
मकरन्दकणारुणम् सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीम् श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमं मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितं पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमं मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां
सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमं मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं
मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमाम् मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कवरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमां मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां
कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धास प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कवरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमाम् मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धास प्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कवरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमाम् मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां
कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कवरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमम् मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदां वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु। श्वेतचम्पकवर्णाभां गङ्गां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कवरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितां पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमम् मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां सकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट
पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यैः संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीं श्रीगङ्गादेव्यार्पणमस्तु।